महोदय एकः प्रश्नः हाँ। अस्ति। um, उच्यते। visargasya shabda, you explained in combination with the ushma sound and all that, but I've heard different scholars saying you should pronounce the echo sound, aha, that echo. Some people say you should not pronounce the echo. Which is the correct? वर्णानाम् उच्चारणस्थानानि किञ्चित् अग्रे आरभ्यन्ते अत्रैव तत्र वयं किञ्चित् तत्र स्पष्टतां कर्तुं प्रयत्नं कुर्मः। अद्यतनकक्षायां स एव विषयः भवति, कः वर्णः कथम् उच्चारणीयः इति अद्यतनकक्षायां विषयः भवति। प्रथमं तस्मात् पूर्वं प्रश्नान् किञ्चित् दृष्ट्वा ततः परं तत्र प्रविशामः। धन्यवादः। एवं प्रश्नानां कृते एव अयं समयः। अस्तु अस्तु, तर्हि मम प्रश्नः ह्यः इत्युक्ते यस्टर्डे ह्यः एवं ज्ञान विज्ञान एतत् उच्चारणं मध्ये ह य प्रथमे ह अनन्तरं य अथवा प्रथमे य अनन्तरं ह नाम गतदिनम् इत्यर्थे प्रथमम् अन्तस्थवर्णस्य उच्चारणं तदनन्तरमेव हकारस्य उच्चारणं यः इत्येव। यः इदानीं तत्र अन्यदपि उक्तं, नाम यः इति तत्र हकारस्य अनुनासिकत्वमपि अपेक्षितमिति इति अन्यत्र शिक्षायाम् उक्तं। वयं पाणिनीयव्याकरणदृष्ट्या ह्यः दृष्टवन्तः, परन्तु पाणिनीयशिक्षायाः इतरासु अपि शिक्षासु अत्र विषये महान् विचारः वर्तते। तत्रापि नाम हकारस्य अनुनासिकत्वम् अङ्गीकृतं। यदा अनुनासिकवर्णानां योगः हकारस्य भवति तदा हकारस्य अनुनासिकत्वं भवितव्यम् इति। तत्रापि अयमेव विषयः भवति। गृह्णाति इत्यत्र हकारस्य अनुनासिकत्वं कथं भवति इत्युक्ते नाम औरस्यं भवति चेदेव भवति। नाम सः हकारः उरोभागे भवति चेदेव सः अनुनासिकः भवति, नो चेत् सः अनुनासिकः अपि न भवति। क्वचित् नाम तत्रैव न व्यासशिक्षायाम् एवं अन्यत्र लोमसशिक्षायां मया दृष्टम्, इतरत्रापि शिक्षासु एवं भवति, परन्तु सर्वाः शिक्षाः मया द्रष्टुं न शक्ताः। भवन्तः कालान्तरे पश्यन्ति इति अहम् आशासे। अत्र कक्षायाः लक्ष्यं तदेव, अस्माकम् अनुभवं स्वीकृत्य अपेक्षितशिक्षा सामग्रीं सर्वमपि स्वीकृत्य कस्य वर्णस्य उच्चारणं कथं भवेदिति निश्चयः कर्तव्यः। आदौ तत्र प्रथमं तावत् शिष्टाचारः एकस्तु वर्तते, परन्तु वयं सर्वमपि शिष्टाचारः इति वदामः तर्हि निर्णायकत्वं न भवति। निर्णायकत्वं कथञ्चिदपि यत्र न सम्भवति तत्र शिष्टव्यवहारः अङ्गीकर्तव्यः, परन्तु तस्मात् पूर्वं शास्त्रप्रामाण्यमपि अस्माभिः अङ्गीकर्तव्यम्। शास्त्रप्रामाण्ये अस्माकं लोपः कोऽपि नास्ति। शिक्षावाङ्मयम् अत्यन्तं महद्विद्यते। अद्य प्रातः मया वाट्सप् द्वारा केवलं पाणिनीयशिक्षाविषये किञ्चित् प्रेषितं। पाणिनीयशिक्षाविषये मयापि तावदेव लब्धम्। ततः अग्रे मया पाणिनीयशिक्षाविषये किमपि न लब्धं। नाम सूत्राणि तु लब्धानि, सूत्राणि मया न प्रेषितानि। आपिशैलीशिक्षा पाणिनीयशिक्षा सूत्राण्यपि मया प्राप्तानि। भवन्तः अपि इंटरनेट माध्यमेन प्राप्तुं शक्नुवन्ति। मया यद्यत् प्राप्तं तत् सर्वं इंटरनेट द्वारा एव प्राप्तं। पाणिनीयशिक्षां परित्यज्य अपि इतराः बह्व्यः शिक्षाः सन्ति। प्रातिशाख्यानां तु संख्या अपि महती वर्तते। अतः नाम विद्यमानम् एतत् सर्वं वाङ्मयं पठित्वा यावच्छक्ति अवगमनपूर्वकम् अनुभवपूर्वकं तत् पठित्वा तदनन्तरम् अस्माकं शिष्टाचारः कथमस्ति इत्येतद् उभयमपि संलक्ष्य कथं वस्य वर्णस्य कस्यापि उच्चारणं कर्तव्यमिति अन्ततो गत्वा निश्चेतव्यम्। इदानीं केवलं शिष्टाचारः इत्येव वदामः तर्हि मम शिष्टाचारः एवमेव अस्ति इति एके अन्यथा वदन्ति, इतरे अन्यथा वदन्ति। अतः तत्र चर्चायाः अवसरः महान् वर्तते। शास्त्रप्रमाणपूर्वकं शिष्टाचार अङ्गीकारः भवति चेत् वरमिति अहं चिन्तयामि। एवमेव भवेदिति राजाज्ञा नास्ति, परन्तु शास्त्रप्रामाण्यं परित्यज्य केवलं शिष्टाचारः एव इति वदामः तर्हि तत्तु सर्वथा प्रमाणदूरं भवति इति चिन्तनम्। अतः
ह्यः हकार पञ्चमवर्ण एवं हकार अन्तस्थवर्ण-विषये यद्यत् अस्माभिः कक्षायां चिन्तितं तत्सर्वं केवलं पाणिनीयव्याकरणे एव अनुमतमिति नास्ति, पाणिनीयशिक्षायामेव अनुमतमिति नास्ति, अन्यत्रापि शिक्षासु अयं विचारः कृतः, परन्तु क्वचित् तत्र विवरणे भेदः वर्तते। नाम हकारस्य आनुनासिकत्वम् अपेक्षितमिति कुत्रचित् उक्तं, तत् अन्यत्र तत्रैव फुट्नोट्स् मध्ये लिखितं वर्तते, केचित्तु औरस्यम् इति वदन्ति इति। तत्र प्रमाणत्वेन पाणिनीयशिक्षा न दत्ता, अन्या कापि शिक्षा दत्ता। अतः वयं एतावन्ति प्रमाणानि दृष्ट्वा एवं वयं निश्चेतुं शक्नुमः, नाम तस्य हकारस्य उत्पत्तिस्थानं वरः इत्येव। तद् यदा तद् उत्पत्तिस्थानं वरः भवति तदा अनायासेन तत्र अनुनासिकत्वमपि वर्तते। वरस्थानमपि भवति, अनुनासिकं नास्ति इति तु नास्ति। भवद्भिः अवगतमिति अहं चिन्तयामि। आम् महोदय। अस्तु महोदय, तत्र यदा हकारः पञ्चमवर्णेन संयुक्तः वर्तते तत्रैव अनुनासिकत्वं वर्तते खलु, न तु अन्तस्थानां कृते। अन्तस्थानां विषयेपि तत्र एवमेव उक्तं, नाम व्यासशिक्षायामपि उक्तम्। अन्तस्थानां विषये अस्माकम् अनुभवः नास्ति। इदानीं कुत्र नास्ति इत्युक्ते ह्यः इत्यत्र नास्ति, परन्तु किं मलयति ह्लादयति इत्यादिषु तु ह्लादयति इत्यत्र ल्हा इत्यत्र हकारस्य अन्नासिकत्वमपि, नाम अन्नासिकत्वम् अस्ति वा न वा इति अहं मम अनुभवेन वदामि, अन्नासिकत्वम् अस्ति इति। भवता उच्यते भवताम् अनुभवे अन्नासिकत्वं नास्ति इति। एतत् सर्वम् अनुभववेद्यम् इति अन्ततो गत्वा स्थितं वर्तते। एतत् पाणिनीयव्याकरणेनैव पाणिनीयशिक्षाया एव अङ्गीकृतम् इति नास्ति। इतराभिः अपि शिक्षाभिः अयं विषयः अङ्गीकृतः, परन्तु अयं विषयः सर्वदापि चर्चाविषयः एव। बहवः वदन्ति एतद् वक्तव्यं, बहवः वदन्ति एतद् न वक्तव्यं। यावत् शक्ति शास्त्रप्रमाणपूर्वकम् अङ्गीकर्तव्यम् इत्युक्ते पाणिनीयशिक्षाम् एवं इतराः शिक्षाश्च परिशील्य अनुनासिकत्वम् अङ्गीकर्तव्यम् इत्येव अहम् एतावत्पर्यन्तं विश्वसिमि। इदानीं मया यदुच्यते तद् आजीवनं भवति इति अहं वक्तुं न शक्नोमि, यतः मया किञ्चित् नाम शिक्षावाङ्मयम् अत्यधिकं मया न पठितं, तत् स्वायत्ती न कृतं, तद् न जीर्णितं, परन्तु इदानीम् एवं विश्वसिमि अहम्। यावद् मया दृष्टं पाणिनीयशिक्षाम् एवं इतराश्च शिक्षाः पठित्वा मया यद् अनुभूतं तावदत्र मया उच्यते। यदि इतरेषामपि ग्रन्थानाम् अवलोकनेन मम अभिप्रायः कदाचित् भिद्येत, अहं कथञ्चिदपि पुनः अहं सूचयामि भवतः सर्वान्। अतः भवन्तः अपि मया यदुच्यते तमेव सिद्धान्तमिति स्वीकृत्य न गच्छन्तु। भवन्तः अपि उपलब्धवाङ्मयं पश्यन्तु, तत्र अनुभवं पश्यन्तु, उभयोः साकल्येन कञ्चन निर्णयं स्वीकृत्य तदनुसारेण नाम सिद्धान्तादिकम् अङ्गीकुर्वन्तु। हरि ओम् महोदय, वर्गीय पञ्चमवर्णेन सह यदा हकारः उच्चारणं भवति तदा तु पञ्चम अनुनासिकवर्णस्य उच्चारणं प्रथमं भवति, तदनन्तरं हकारस्य इति स्पष्टम्। अन्तस्थवर्णेन सह यथा आह्लाद इति शब्दं भवान्, तत्र आह्लाद इति साधु वा आह्लाद इति साधु वा? आह्लाद इति भवति चेत् यथा पञ्चमवर्णस्य प्रथमम् उच्चारणं तादृशमेव भवति, परन्तु आह्लाद इति भवति चेत् तद् विपरीतम् उच्चारणं भवति। किं साधु इति वयं मन्यामः? अत्र शिक्षायां पाणिनीयशिक्षायां किमुक्तम्? अन्तस्थाभिश्च संयुतं हकारं वरस्यं विद्यात् इत्येव अत्र शिक्षायाम् उक्तम्। अतः अन्तस्थवर्णः लकारः भवति इति कृत्वा तेन संयुक्तः हकारः अपि वरस्येव जन्यते इत्येव अङ्गीकर्तव्यम्। चेत् आह्लादः इत्येव वक्तव्यम्। आह्लादः इत्येव वक्तव्यं, परन्तु जनाः एवं न वदन्ति। तत्र वयं कारणं किमपि वक्तुं न शक्नुमः। अन्ये बहवः
नाम नाम लिपिविषये अपि चर्चां कृतवन्तः। लिपिः भिन्ना एवं उच्चारणमपि भिन्नं। नाम संस्कृतलिपिः देवनागरीलिपिः प्रामाणिकी एव लिपिः, तत्र शुद्धता वर्तते, बहुभिः सम्यक् विचिन्त्य एव लिपिः साधिता, तत्र शङ्का नास्ति। परन्तु यथा ह्यः एकेन अमित् महोदयेन प्रायः इकार चिह्नीकरणे अस्माभिः यथा ककारम् उच्चार्य तदनन्तरम् इकारम् उच्चारण अभ्यासः अस्माकं वर्तते, तद्वदेव अत्रापि कश्चन अपवादः अस्ति इत्येव अङ्गीकर्तव्यं लिपिविषये। मातृभाषाणां लिपयस्तु अत्र प्रमाणभूताः न भवन्ति, यतः मातृभाषा लिपिषु वयं प्रथमं नाम हकारमेव लिखामः। यावदहं नाम तेलुगु एवं कन्नड इतराः भाषाः अहं गूगल ट्रान्स्लेट् द्वारा अहं ज्ञातवान्, तत्र प्रथमं हकारः एव वर्तते, तदनन्तरं मकारः वर्तते। सः लेखन विचारः, इदानीं तं विचारम् अपरिगणय्य मया उच्यते। नाम संयुक्त अक्षराणां लिपिलेखनक्रमः विद्येत्, तद् केवलम् अयं भेदः आकारविषये एव वर्तते, अन्यत्र नास्ति। इदानीं भवन्तः संयुक्तवर्णानि संयुक्ताक्षराणि इत्युक्ते क्ष, त्र, श्र, ज्ञ इत्यादीनि बहूनि सन्ति, तत्र सर्वत्रापि एवं नास्ति। यं वर्णं वयं प्रथमं वदामः तमेव वर्णं प्रथमं लिप्या सूचयामः। अयम् अपवादः केवलं हकार अनुनासिक हकार अन्तस्थ वर्णानामेव वर्तते, अन्यत्र न दृश्यते। महोदय, यदि तथा स्यात् तत्र जिह्वामूलीयः इत्यत्रापि हकारवकारौ संयुक्तौ स्तः। जिह्वामूलीय इत्येव वक्तव्यम्। एवं सम्यक्। जिह्वा वा जिह्वा? जिह्वामूलीयम् इत्येव, परन्तु एतादृशम् उच्चारणं किञ्चित् नूत्नं वर्तते बहूनाम्, अतः एतत् साधु वा न वा इति विचिकित्सा वर्तते। परन्तु पाणिनीयव्याकरणम् आश्रित्य एतदेव वक्तव्यम् इति अहम् एतावत्पर्यन्तं विश्वसिमि। परन्तु न केवलं पाणिनीयशिक्षा, इतराः अपि शिक्षाः अत्र प्रमाणभूताः दरीदृश्यन्ते। अतः एतावत्पर्यन्तम् अहं तथा विश्वसिमि। तदनन्तरं यदि मम अनुभवः ग्रन्थान्तरैः किञ्चित् भिन्नः भविष्यति यदि, तदा अहं सूचयामि। यदि भवन्तः अपि तादृशं शास्त्रपूर्वकं अनुभवं किञ्चित् प्राप्नुवन्ति तर्हि तदपि मां सूचयन्तु, ततः वयं किञ्चित् निर्णयं कुर्मः। सो आर्यः वा आर्यः? आर्यः वा आर्यः? रेफस्य विषयः नास्ति अत्र। ओ, रेफस्य नास्ति। न अत्र अत्र केवलं हकार अन्तस्थवर्णानामेव विचारः अस्माभिः क्रियते। इदानीम् आर्य इत्यत्र रेफः वर्तते, परन्तु हकारः नास्ति। अर्हति, अकृति। परन्तु वैदिकम् उच्चारणमपि अत्र अस्माभिः परिगणितव्यम् अस्ति वस्तुतः। इदानीं नाम देशे बहुधा वेद अध्ययन अध्यापनरीतिः वर्तते, तत्र वयं सर्वत्रापि साकल्येन नाम एकया रीत्या द्रष्टुं न शक्नुमः। उत्सर्गापवादरीतिः सर्वत्रापि भवति, सर्वत्रापि वेदे विशिष्य तत्तच्छाखा प्रातिशाख्यादिकमपि द्रष्टव्यं भवति। अतः एतत् वयं सामान्यम् उच्चारणमिति स्वीकृत्य यत्र विशेषाः भवन्ति तत्र वयं शास्त्रपूर्वकम् अन्यान्यपि प्रमाणानि स्वीकृत्य अनुभवद्वारा कञ्चन सिद्धान्तं वक्तुं शक्नुमः। परन्तु तत्र महोदय जिह्वा इत्यत्र अनचि च इति सूत्रेण तत्र हकारस्य द्वित्वं भवति वा? भवति खलु? सा रीतिः भिन्ना। इदानीं पाणिनीयव्याकरणसूत्राणि अत्र इत्युक्ते यदि हकारस्य यतः वयं केवलं शिक्षाविषये स्मः, पाणिनीयव्याकरणसूत्राणां विषये सा रीतिः पुनः भिन्ना भविष्यति। तदर्थं पुनः चर्चायाः भिन्नः समयः देयः भवति। अस्मिन्नेव समये वयं तत्सर्वम् एवं सम्मिश्रयितुं न शक्नुमः।
मम विचिकित्सा एवं वर्तते यदि अवगतम्। तत्र नाम यर् अनन्तरं नास्ति इति भवताम् आशयः। एवं यदि हकारस्य द्वित्वं हा। स्यात् तत्र हकारस्य यः अकारः आदौ वर्तते तस्यापि उच्चारणं भवेत् खलु। यदि तथा स्यात् जिह्वा इति न भवति इति। एवं तत्र प्रक्रिया नाम प्रक्रियायां तदपि विचारणीयं, परन्तु इदानीं तादृशविचारः नाम सर्वमपि एकमेव विचारं नाम एकवारमेव विचारं कुर्मः तर्हि सिद्धान्तः कोऽपि न भवति। प्रथमम् अयं विषयः कश्चन सिद्धः, तदा अस्मिन् पदे अयं पुनः प्रश्नः वर्तते इति वयं पृथक् विचारयितुं शक्नुमः। साधु तत्र मम अवगमनम् एवमस्ति, यदि हकारः संयुक्तः वर्तते तदा उरस्यः इति तत्र उरसि वर्तते इति तत्र उच्चारणं। यदि असंयुक्तः वर्तते इत्युक्ते तत्र कण्ठ्यः इति। नासिकत्वं यत्र वर्तते हकारस्य उच्चारणं द्वितीये यत्र वर्तते इत्युक्ते तत्र कौण्डिन्यशिक्षायाम् एवं वर्तते। यदा हकारः कौण्डिन्यशिक्षा न दृष्टा, मया व्यासशिक्षा दृष्टा। एवं व्यासशिक्षायामपि तत्र अन्यत् फुट्नोट्स् मध्ये दत्तमस्ति। उत्तमं। भवद्भिः कौण्डिन्यशिक्षायां किं दृष्टम्? एवमस्ति। अयं विचारः तु बहुकालात् वर्तते एव। अहमपि बहुधा बहुभिः सह विचारं कृतवान्। इत्युक्ते अहं गुरुमुखेन वेदम् अधीतवान्, तत्र तु ब्रह्मा इत्यादि एव उच्चारणं भवेत्। अस्य प्रमाणं कुत्र वर्तते इति प्रश्नः बहुकालात् वर्तते एव, परन्तु कौण्डिन्यशिक्षायां तु स्पष्टं वर्तते। कौण्डिन्यशिक्षायां स्पष्टं वर्तते हकारः तत्र सर्वैः पञ्चभिः वर्णैः सह न संयुक्तः वर्तते, केवलं दन्त्यनकारः, मूर्धन्यणकारः अपि च मकारः, त्रिभिः वर्णैः एव हकारः संयुक्तः सर्वत्र दृश्यते इति। यदा तथा सति तत्र हकारस्य नासिकत्वम् अपि अस्ति, हकारस्य उच्चारणमपि द्वितीयं भवति इति तत्र वाक्यं वर्तते कौण्डिन्यशिक्षायाम्। अहं तत् प्रेषयामि प्रायेण वाट्सप् ग्रूप् मध्ये। एवम् अत्र व्यासशिक्षा इति अस्ति, तदपि भवन्तः द्रष्टुं शक्नुवन्ति। इतराः शिक्षाः अपि व्यासशिक्षा इत्युक्ते मम शाखायाः शिक्षा एव व्यासशिक्षा इति तत्र शोभनं तत्र दृष्टमस्ति, परन्तु हकारस्य नासिकत्वं कुत्र वर्तते इति न जानामि। तत्रैव उक्तम्। अहं श्लोकमपि वक्तुं शक्नोमि तत्र दृष्ट्वा, परन्तु वयं नाम ये प्रथमस्तरे सन्ति तेषाम् अयं विचारः अवगमने क्लिष्टसाध्यः भवति। अतः यदि एतादृशक्लिष्टविचारः वर्तते तर्हि पृथक् आवां चर्चां कुर्वः। इदानीं यतः इयं सामान्यानाम् अवगमनाय आरब्धा कक्षा, अतः सर्वान् विषयान् एकवारमेव वयं एतेषाम् उपरि पातयामः तर्हि एते पुनः भीताः भवन्ति, शिक्षायां तेषां रुचिः ह्रासः भवति। एवं सत्यम्। अस्तु, तर्हि अन्ये प्रश्नाः सन्ति चेत् क्षणद्वयं प्रष्टुं शक्नुवन्ति। एतद् हकार उच्चारणविषयं परित्यज्य। महोदय नमो नमः। व्यासशिक्षायाः PDF अस्ति चेत् कृपया प्रेषयतु ग्रूप् मध्ये, वाट्सप् मध्ये। अस्तु शिक्षाः इदानीम् आसक्तिः अस्ति इति कृत्वा सर्वाः शिक्षाः एकवारमेव पश्यन्ति तर्हि पुनः क्लेशः भवति। भवद्भिः पाणिनीयशिक्षादिकं यदि अवगतं, यदि भवतां किञ्चित् स्तरः उन्नतः भवति, तदा भवन्तः सर्वाः शिक्षाः पठितुं शक्नुवन्ति। पाणिनीयशिक्षा व्याख्यानान्यपि पठितुं शक्नुवन्ति। आरम्भस्तरे के सन्ति, नाम मध्यमे स्तरे के सन्ति, उत्तमे स्तरे के सन्ति, ते येषां व्युत्पत्तिः कीदृशी अस्ति इति मया किमपि न ज्ञायते। अतः मया आरम्भे पुस्तकानां नामानि वा टीकानां नामानि वा किमपि नोक्तानि। यतः आरम्भकक्षा इत्युक्ते मया आरम्भे स्तरे एव जनाः भवन्ति इति चिन्तितं, परन्तु अत्र महान् प्रमोदः। एवं कक्षा किञ्चित् दृढा दृश्यते। अतः अहं ह्यः तान् प्रेषितवान्, ह्यः वा अद्य वा न स्मरामि, परन्तु इतोपि सन्ति। मया तावदेव प्रेषितं, परन्तु व्यासशिक्षा मम शाखायाः प्रधानशिक्षा इति अहं अवश्यं प्रेषयामि। अस्तु, अहं प्रेषयामि, चिन्ता मास्तु, प्रेषयामि। धन्यवादः। इयं कक्षा केवलं सर्वेषां शिक्षावाङ्मये उत्साहवर्धनाय। अतः
ये किञ्चित् जामिताम् अनुभवन्ति अनया चर्चया किञ्चित् तथा मा अनुभवन्तु, किञ्चित् सहनेन शृण्वन्तु। इतोपि एतद्विषये अधिकं विचारं न कुर्मः। येषाम् इच्छा वर्तते ते पृथक् वयं सर्वे मिलित्वा चर्चादिकं कर्तुं शक्नुमः। यतः कश्चन निर्णयः प्राप्तव्यः इत्युक्ते चर्चया एव सिद्ध्यति, नो चेत् न सिद्ध्यति। परन्तु चर्चायां सर्वेपि एकस्मिन्नेव स्तरे भवेयुः। एकः एकस्मिन् स्तरे, अपरः अन्यस्मिन् स्तरे, इतरः कुत्रापि एवं भवति तर्हि चर्चा नाम सफला न भवति, प्रायः विफला वा अफला वा भवति। अस्तु अस्तु वयं उच्यताम्। महोदय अहं वाट्सएप ग्रुप मध्ये नास्मि, कथं प्रवेष्टव्यं तत्र? वसुधा महोदय वर्तते वा? नो चेत् क्षणमेकम् अहं लिंक प्रेषयामि, अहमेव प्रेषयामि। आमाम् अस्तु अस्तु। ह्यः ये नासन् भवन्तः अत्र प्रवेष्टुं शक्नुवन्ति। अहं लिंक प्रेषयामि, क्षणमेकम्। कथम्? अत्र चाट् मध्ये मया स्थाप्यते। ह्यः ये नासन् ते आगन्तुं शक्नुवन्ति, ते प्रवेष्टुं शक्नुवन्ति, सर्वान् शिक्षासम्बद्धविषयान् प्रस्तोतुं शक्नुवन्ति, स्वाभिप्राय आविष्करणादिकं कर्तुं शक्नुवन्ति। अस्तु, धन्यवादः। अस्तु, एतत् प्रतिदिनं न प्रेष्यते, यदा प्रेष्यते तदा भवतां मित्राणि ये भवन्ति तेभ्यः अपि भवन्तः प्रेषयन्तु, ये अत्र नागताः। यतः प्रतिदिनं एके आगच्छन्ति एके नागच्छन्ति, मया किमपि न ज्ञायते, क्षम्यताम्। अस्तु, वयं प्रार्थना कृता एव किञ्चित् एकवारं पारायणं कृत्वा तदनन्तरं वयं नूतनश्लोकान् पठामः। अहं स्क्रीन् शेर् करोमि। सर्वेषां सकाशे इदानीं पाणिनिशिक्षा वर्तते इति अहम् आशासे। भवन्तः भवतां समीपे विद्यमानं पुस्तकं दृष्ट्वा अत्र ये पारायणं कुर्वन्ति ते उच्चैः कुर्वन्तु, इतरे सर्वेपि किञ्चित् शनैः कुर्वन्तु। अस्तु, भवन्तः स्क्रीन् द्रष्टुं शक्नुवन्ति खलु? अहं यद् दर्शयितुम् इच्छामि तदेव द्रष्टुं शक्नुवन्ति वा न वा? अन्यद् अथवा अन्यदपि किञ्चित्? एवम्, आं दृश्यते दृश्यते। एवम्, एकेपि पारायणं कुर्वन्ति वा? एकवारमेव, यतः अस्माभिः चर्चायामेव महान् समयः यापितः, अतः एकवारमेव पारायणं कृत्वा तदनन्तरं नूतन श्लोकं पश्यामः। एकेपि कुर्वन्ति वा? अहं करोमि महोदय। राधिका। एवम् एवम्। भवान् स्क्रीन् परिवर्तयति वा? श्लोकं परिवर्तयतु भवान्। स्क्रीन् दृष्ट्वा एव। अस्तु अस्तु। अथ शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा, शास्त्रानुपूर्वं तद्विद्याद् यथोक्तं लोकवेदयोः। प्रसिद्धामपि शब्दार्थम् अविज्ञातम् अबुद्धिभिः, पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम्। त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः, प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा। स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः, यादयश्च स्मृताः ह्यष्टौ चत्वारश्च यमाः स्मृताः। अनुस्वारो विसर्गश्च खप्पौ चापि पराश्रितौ, दुःस्पृष्टश्चेति विज्ञेयो लिकारः प्लुत एव च। आत्मा बुद्ध्या समेत्यार्थान् मनो युङ्क्ते विवक्षया, मनः कार्याग्निमाहन्ति सप्रेरति मारुतम्। मारुतस्तु रसि चरन् मन्द्रं जनयति स्वरं, प्रातः सवनयोगं तं छन्दो गायत्रमाश्रितम्। कंठे माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगं, तारं तार्तीयसवनं
शीर्षण्यं जागतानुगम् सोदीर्णो मूर्ध्न्यभिहतो वक्रमापद्यमारुतः वर्णान् जनयते क्षणमेकम् तेषां अत्र टङ्कणदोषः वर्तते मया अयं दोषः न परिष्कृतः वक्त्रमापद्य वक्रमिति अत्र आगतं क्षम्यतां तदर्थं वक्त्रमापद्य वक्त्रं नाम मुखं प्राप्य इत्यर्थः वक्त्रं सोदीर्णो मूर्ध्न्यभिहतो वक्त्रमापाद्यमारुतः वर्णान् आपद्य वक्त्रमापद्य मारुतः वक्त्रमापद्यमारुतः वर्णान् जनयते तेषां विभागः पञ्चधा स्मृतः स्वरतः कालतस्थानात् प्रयत्नानुप्रदानतः इति वर्णविदः प्राहुर्निपुणं तन्निबोधत उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः ह्रस्वो दीर्घः प्लुत इति कालतो नियमा अचि उदात्ते निषादगान्धारावनुदात्त ऋषभधैवतौ स्वरितप्रभवाह्येते षड्जमध्यमपञ्चमाः अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ च तालु च ओभावश्च विवृत्तिश्च शशसा रेफ एव च जिह्वामूलमुपध्मा च गतिरष्टविधोष्मणः यद्यो भावप्रसन्धानम् उकारादिपरं पदं स्वरान्तं तादृशं विद्याद् यदन्यद्व्यक्तमूष्मणः हकारं पञ्चमैर्युक्तम् अन्तःस्थाभिश्च संयुतम् उरस्यन्तं विजानीयात् कण्ठ्यमाहुरसंयुतम् एवं धन्यवादः एतावत्पर्यन्तं यः अस्माभिः दृष्टम् अत्र एकं वक्तव्यं कुत्र इत्युक्ते वदामि क्षणमेकम् अत्र अस्मिन् श्लोके पञ्चमे श्लोके भवन्तः पश्यन्तु दुष्पृष्टश्चेति विज्ञेयो लुकारः प्लुत एव च इत्येव सर्वत्र पुस्तकेषु पाठः वर्तते दुष्पृष्टश्चेति विज्ञेयो लुकारः इत्येव पाठः तत्र शङ्का स्यात् ह्यः उद्भावितापि काचित् विज्ञेयः इति वर्तते तदा लुकारः इत्यत्र लुकाररूपे अचिपरे अत्र रेफस्थानिकस्य यकारस्य लोपो भूत्वा विज्ञेय लुकारः इत्येव भवेत् खलु इति कश्चन नाम सन्देहः उद्भावितः परन्तु सर्वत्रापि विज्ञेयो इत्येव वर्तते अतः एतद् विज्ञेयो इत्येव अङ्गीकर्तव्यम् एकम् अन्यदपि स्वराः विंशतिरेकश्च इति आदौ प्रतिज्ञा कृता स्वराः एकविंशतिः स्वराः सन्ति इत्युक्तं तत्र एकविंशतौ स्वरेषु प्लुतलूकारः नास्ति प्लुतलूकारः स्वरेषु न भवति अतः अयं प्लुतलूकारः स्वरः नास्ति इति कृत्वा अत्र लोपः नास्ति इति मया एतावत्पर्यन्तं तथा निश्चितं यदि अयमपि स्वरः स्यात् तर्हि तत्र पुनः पृथक् कथनस्य अपेक्षा नास्ति प्रथमं तत्र कारणं स्वराः विंशतिरेकश्च इत्युक्तौ छन्दसः पूर्तये तथा उक्तम् इति समाधानापेक्षया लुकारस्य अच्त्वं नास्ति इति अङ्गीकर्तव्यं वा इति अहं चिन्तयामि अयं सिद्धान्तः नास्ति मया सम्यक् न ज्ञायते परन्तु सर्वत्रापि विज्ञेयो इति पाठमाश्रित्य कुत्रापि एतद् विषये व्याख्यानादिकं न वर्तते इति कृत्वा मया एवं चिन्त्यते अस्य प्रामाण्यं मया न ज्ञायते प्रामाण्यम् इत्युक्ते तत्र पृथक् कथनम् एवं सर्वत्रापि विज्ञेयो इति ओकारदर्शनं भवन्तः अपि चिन्तयन्तु अत्र यदि भवन्तः अन्यत् कारणं पश्यन्ति तर्हि मां सूचयन्तु महोदय तत्र लकारस्य प्लुत एव च इति कथनस्य आशयः एवमस्ति यतोहि अ इ ऋ इति अ इ उ ऋ इति एतेषां दीर्घः अपि वस्तुतः वर्तते
परन्तु लकारस्य दीर्घो नास्ति इति कथनस्य आशयः तत्र पृथ एव च इति। दीर्घो नास्ति इति कथनेन अयमाशयः अयमेव आशयः इत्युक्ते अत्र ओकारः कथम् उच्यते? अयम् आशयः समीचीनः, अयमपि अर्थः भवितुमर्हति, परन्तु अत्र ओकारस्य साधुत्वं कथं वक्तुं शक्यते? मन्निकटे यत् पुस्तकं वर्तते अथवा यो ग्रन्थः वर्तते तत्र विज्ञेय लिकारः पृथ एव च इत्येव वर्तते। तत्र एकत्रैव पुस्तके तथा अस्ति, अन्यत्र मया 3 ग्रन्थाः इदानीं दृष्टाः, त्रिष्वपि विज्ञेयो विज्ञेयो इति ओकारः एव वर्तते। एकत्र विज्ञेयः इति दीर्घः वर्तते, वयं तथा विज्ञेयः इति वदामः तर्हि तत्र समस्या एव नास्ति, भवताम् अर्थः युज्यते। एवं अहमपि परिशीलयामि एकवारं। पश्यन्तु, अहम् एतदेव समाधानमिति न कथयामि, परन्तु मम बुद्धौ तथैव आयाति। अहं वस्तुतः उक्तवान्, यावन् मया ज्ञायते तावत् ज्ञायते इति उच्यते, यत्र न ज्ञायते तत्र न ज्ञायते इति उच्यते। अस्तु, भवन्तः अपि चिन्तयन्तु, परन्तु समाधानं किञ्चित् यावत् शक्ति समुचितं भवेत् इत्येव विषयः। अस्तु, अयं विषयः मया वक्तुम् इष्टः आसीत्, उक्तः। इदानीं प्रकृतम् अनुसरामः। इदानीम् अत्र उच्यते वर्णानां स्थानानि। इदानीम् अत्र विषयः, अस्माकं समयः अस्ति, चिन्ता नास्ति। इदानीम् अत्र श्लोकः कण्ठ्यौ अहौ इचुयशाः तालव्याः ओष्ठजावुः स्युः मूर्धन्याः ऋटुरसाः दन्ताः लुतरसाः स्मृताः इति। इदानीं कण्ठ्यौ अहौ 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 नाम अकार हकारौ, अहौ कण्ठ्यौ अकार हकारौ कण्ठ्यौ नाम कण्ठे भवौ विज्ञेयौ इत्यर्थः। अहौ नाम अत्र हकारपदेन केवलम् असंयुतः नाम केनापि असंयुक्तः हकारः एव ग्राह्यः। पूर्वतन श्लोके तथैव उक्तत्वात् अकार हकारौ कण्ठदेशौ जन्यौ इति प्रत्येतव्यौ। अ ह इत्यत्र अ इति उच्चारणे उच्चारणस्थानं कण्ठः, उच्चारणप्रयत्नः कः इति अग्रे वक्ष्यते। इदानीं वर्णानां स्थानानि उच्यन्ते, तत्र अकारस्य उच्चारणस्थानं कण्ठः इति अत्र शिक्षायाम् एकमुक्तं। परन्तु अन्यत्र सर्वमुखस्थम् अवर्णमेके इच्छन्ति इति अन्यत्र उक्तं, नाम अवर्णः सर्वस्मिन् मुखे जन्यते इति अन्यत्र उक्तम्। अत्र नाम एकमेव मतं नास्ति अस्माकम्, आरम्भात् इमे विचाराः आगच्छन्तः सन्ति इति कृत्वा बहुविध अभिप्रायाः सन्ति। अत्र एवम् अस्ति इति कथने एवं तात्पर्यम्। स्कंदनारायणवर्य कृपया म्यूट करोतु। स्कंदनारायणवर्य कृपया म्यूट करोतु। अहौ कण्ठ्यौ अकारः हकारौ कण्ठदेशे जन्यौ इति ज्ञातव्यौ। अनन्तरम् इचुयशाः तालव्याः इ चु य श इत्येते वर्णाः, नाम इ नाम इकारः, चु नाम चवर्गीयाः, या नाम यकारः, श नाम शकारः। एते वर्णाः तालव्याः नाम तालुनि जन्याः। इदानीं तालु नाम किम् इति अस्माकं बहूनां सन्देहः। अत्र मम सकाशे एकं चित्रमस्ति, अत्र अहं स्क्रीन् शेर् कर्तुं प्रयत्नं करोमि। क्षणमेकम्, एतदहम् आफ् करोमि, पुनः अहं शेर् करोमि। अन्यदपि चित्रमस्ति, क्षणमेकम्। तत्र इदानीम् अहौ एतावत्पर्यन्तं किञ्चित् वदन् अहं तत् पश्यामि। अहौ कण्ठता अहौ एवम् इचुयशाः तालव्याः, इकारः एवं चवर्गीयाः यकारः शकारः, एते सर्वेपि तालव्याः भवन्ति, तालुनि जन्यन्ते। ऋटुरसाः मूर्धजाः, ऋटु राश इत्येते वर्णाः मूर्धजाः, मूर्ध्नि जन्यन्ते इत्यर्थः। मूर्धा नाम किं, तालव्याः नाम किम् इति अत्र संस्कृत किञ्चित् चित्रं वर्तते, अत्र अस्माकं महोदयेय प्रेषितं, तत् पश्यामि क्षणमेकम्। यदि तत् भवन्तः पश्यन्ति तर्हि किञ्चित् स्पष्टम् अवगन्तुं शक्नुवन्ति। महोदय, इचुयशानां तालु ऋटुरसाणां मूर्धा इति उक्तं,
अकुह विसर्जनीयानां कण्ठः इति अस्ति, तत्र भवता अस्मिन् श्लोके केवल अहौ इति अस्ति। एवम् अग्रे आगमिष्यति कवर्गविषये। इदानीं कौमुद्यां लघुकौमुद्याम् अकुह विसर्जनीयानां कण्ठः इत्येषाणां तालु इत्यादिकम् उच्यते, परन्तु अत्र तथा न उच्यते। अत्र रीतिः भिन्ना वर्तते। किञ्चित् महान् भेदः नास्ति, परन्तु कश्चन भेदः वर्तते। अग्रे अत्रैव मूले एव आगमिष्यति। अस्तु महोदय। एवम्। भवन्तः सर्वेपि द्रष्टुं शक्नुवन्ति वा? आं महोदय। एवम्। अत्र इदानीं कण्ठः नाम अयं प्रदेशः कण्ठः जिह्वामूलमिति उच्यते। जिह्वामूलमपि अत्रैव समीपे भवति। जिह्वा नाम मध्ये विद्यमाना इयं जिह्वा, अस्य मूलम् एतत्। प्रथमम् इदानीं वयं तत् पठनपूर्वकं पश्यामः। इदानीम् अत्र चित्रे भेदः कश्चन वर्तते। मूर्धस्थाने तालु इति, तालुस्थाने मूर्धा इति भवेत्। मया इतः पूर्वं तथा श्रद्धया न दृष्टं। तालु नाम दान्तमूलानाम् उपरितनः अयं भागः तालु इति उच्यते। स्क्रीन् यत्र नाम भवन्तः कर्सर् द्रष्टुं शक्नुवन्ति खलु महोदय? एकं वक्तव्यं। तत् साधु एव। तालु इति दन्तस्य पृष्ठतः अपि भवति, कण्ठमूर्धयोः मध्ये अपि भवति। तत्तु हॉर्स शू रूपेण तस्य शेप इति पृष्ठतः अपि अस्ति। तालु पृष्ठतः अपि अस्ति इत्युक्ते इदानीं महोदय, तालु is the back of the tongue and the palate. It's called hard palate. Not behind the alveolar ridge. It is just the back of the tongue rises and touches the hard palate and comes down. एवम्। इदानीं अत्र चित्रे भवन्तः पृष्ठमस्ति नाम पृष्ठतः एतत् चिह्नमस्ति इति चिन्तयन्ति वा, नो चेत् कुत्र अस्ति इति भवन्तः चिन्तयन्ति? एतत् दर्शने तत्रापि एतत् भेदः भवति। Mahodaya, the difference between talu and murdha seems to be the tongue touches, in the murdha, the tongue touches vertically. In talu, the tongue touches at an angle. Murdha, तदपि एकमस्ति। इदानीं कुत्र स्पृशति इति एकस्मिन् स्थाने न स्पृशति। इदानीं तालुनः उच्चारणे इदानीं च इति यदा वदन्ति तदा च इति उच्चारणसमये किं भवति? जिह्वायाः भागः नाम कुत्र स्पृशति? जिह्वायाः उपाग्रभागः कुत्र स्पृशति इत्युक्ते जिह्वायाः उपाग्रभागः दन्तमूलानां किञ्चित् उपरि स्पृशति। च इति यदा वदामः तदा च भवन्तः अनुभवेन ज्ञातुं शक्नुवन्ति। च ज छ ज ञ इत्यादिषु जिह्वायाः उपाग्रभागः उपाग्रभागं भवन्तः अवगच्छन्ति वा न वा? जिह्वायाः अग्रभागः यः दृश्यते सः भागः उपाग्रभागः नाम तस्य किञ्चित् पृष्ठतः विद्यमानः भागः। सः भागः कुत्र स्पृशति? दन्तमूलानां किञ्चित् उपरि स्पृशति। कुतः क च ट त प वदन्ति? क ट च प सा रीतिः भवतां आशयः मया ज्ञातः। सा रीतिः भिन्ना नाम कण्ठस्थाने तालुस्थाने एवं क्रमः अस्ति इति। सा रीतिः अपि अस्ति। उत्तमम्। इदानीं वस्तुतः तालु एकमेव भागः वर्तते, तत्रैव अवयवभेदः मूर्धा इति।
तत् दन्तमूलादुपरि जिह्वायाः कण्ठमूलात् उपरि मध्ये यः भागः वर्तते, नाम अस्मात् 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 आरभ्य यः भागः वर्तते सः भागः वस्तुतः एक एव, परन्तु तत्र अवयवभेदः कल्प्यते, कश्चन भागः मूर्धा कश्चन भागः तालु इति। वस्तुतः अत्र एक एव विद्यते अवयवः, तत्रैव अयं भागः एकः अयं भागः अपरः इति, तत्रैव पुनः हार्ड् पैलेट् साफ्ट् पैलेट् इति पुनः तत्र भेदं वदन्ति। तदा रेफशब्दस्य द्वौ शब्दौ स्तः न तालु शब्द क्लोजर टू तालु अल्वा, मूर्ध जय रामः द्वौ स्तः। इदानीम् एतत्तु अन्यासु भाषासु अपि इयं रीतिः वर्तते, भवद्भिः सम्यक् उक्तम्। इदानीं संस्कृतभाषायाम् एवं नास्ति। न संस्कृतभाषायां यदि वयं उच्चारणं समये मूर्ध शब्द अस्ति न, मूर्ध वयं न वदामः, वदामः। इदानीं प्र इत्यनयोः आकारस्य भवन्तः विवृतसंवृतत्वं किञ्चित् भेदेन वदन्ति इति अहं चिन्तयामि। इदानीं प्र इत्यत्र पकाररेफयोः उच्चारणम् एकमेव भवति, तदनन्तरम् आकारस्य उच्चारणभेदः वर्तते। आकारस्य संवृतोच्चारणं भवन्तः प्रायः नाम औत्तराः आकारस्य संवृतोच्चारणं कुर्वन्ति, इतरे दाक्षिणात्याः आकारस्य विवृतोच्चारणं कुर्वन्ति इति उच्यते। तस्य प्रभावः अयमिति अहं चिन्तयामि। भवतां प्रातःकाले प्रीति मूर्ध शब्द अस्ति वा, रेभ शब्द भिन्न अस्ति न। भवन्तः इदानीं हिंदी भाषायां लड़का इति किमपि उच्यते, नाम तत्र रेफस्य अधः किञ्चित् डाट् स्थाप्यते, तद्विषये भवन्तः वदन्ति इति अहं चिन्तयामि। तत्तु संस्कृतभाषायां तदुच्चारणरीतिः नास्ति, अन्यासु भाषासु वर्तते। इदानीं दाक्षिणात्यभाषास्वपि नाम रेफद्वयं वर्तते, रा इति। एकं तु बंडीरा इति तेलुगु भाषायाम् उच्यते, एवं तमिळभाषायाम् अन्यत्रापि नाम रेफस्य उच्चारणप्रकारभेदः वर्तते। वस्तुतः अयं भेदः नाम संस्कृते नास्ति, अन्यासां भाषाणाम् अयं भेदः। पुनः एतद्विषये विचारं कुर्मः, भवन्तः पुनः अपि चिन्तयन्तु। यदहं दृष्टवान् मातृभाषा उच्चारणरीतिः रेफ नाम रेफद्वये वर्तते, भेदेन वर्तते। महोदय अत्र उरस् नास्ति किल अत्र? कुत्र? अस्मिन् चित्रे उरस् इति उरः नास्ति। तर्हि तस्य यतः ब्रह्मा इति शब्दस्य उच्चारणं भवान् उक्तवान् ह्यः वा परह्यः वा, तत्र उरसि उत्पन्नं भवति इति उक्तवान्। परन्तु अत्र चित्रे न दर्शितं तावदेव, अत्र चित्रे न दर्शितम्। इदानीं वर्णोत्पत्तिः नाभिस्थलात् भवति इत्यपि उक्तं, नाम अन्ये शिक्षाम् आश्रित्य नाभिस्थलात् भवति इति। अन्यत्र आयुर्वेदादिवाङ्मयं वा अन्यत् किञ्चित् वयं पश्यामः तर्हि नाम नाभेः नास्ति, नाम मूलाधारादेव वर्णोत्पत्तिः भवति, नाम तस्मादेव शब्दोत्पत्तिः प्रादुर्भवति इति तत्र उच्यते। तत्सर्वम् अत्र चित्रे न दर्शितं। अपि च महोदय अत्र चित्रणे तु केवलम् आभ्यन्तरप्रयत्नानां चित्रणमस्ति, न तु बाह्यप्रयत्नानां।
अत्र स्थानानामेव अस्ति, आभ्यन्तरप्रयत्नानामपि नास्ति। अत्र केवलं वर्णोत्पत्तिस्थानानामेव चित्रमस्ति। आभ्यन्तरप्रयत्नः एतावत् पर्यन्तं न आरब्धः ग्रन्थेऽपि, अग्रे आगमिष्यन्ति, तदा आभ्यन्तरप्रयत्नान् वयं ज्ञास्यामः। तर्हि वर्णोत्पत्तिस्थानम् इत्युक्ते उरः वर्णोत्पत्तिस्थानं नास्ति वा? तर्हि अस्ति एव वर्णोत्पत्तिस्थानमेव, परन्तु अत्र न दर्शितं तावदेव। इदानीम् अस्माकं श्लोकः एव प्रमाणं खलु। इदानीम् अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा इति अत्र पूर्वमेव आगतं खलु। भवतु महोदय, धन्यवादाः। अस्तु, वयं प्रकृतम् अनुसरामः। एवं च एतावत् पर्यन्तं न उच्यते। Sir, namaste. This the two things which are left out is Arga and Nasika, no? Out of that 8. 8 Varnottava. Nasika and so Nasika also not shown here, but Nasika also there clearly. Yes. एवं सम्यक् एवम् उत्तमम्। महोदय, एकवारं पुनः तालु मूर्धा कुत्र अस्ति दृश्यते वा? इदानीं दन्तम् इमे दन्ताः इति चिन्तयन्तु। अत्र विद्यमानाः इमे दन्ताः, इदानीं दन्तानां नाम मूलभागादारभ्य अस्मादारभ्य एतावत् पर्यन्तं नाम एतावत् पर्यन्तं सर्वोऽपि भागः तालु एव, एकमेव भागः। नाम तालु इत्यस्य व्युत्पत्तिः अपि तरन्ति वर्णाः अस्मादिति किमपि उच्यते उनादिसूत्रेषु। लास्या अस्ति चेत् सा सम्यक् स्मरेत्, सा अस्ति एव, सा स्मरेत्। इदानीं वर्णाः तरन्ति इत्युक्ते वर्णाः अस्मात् उत्पद्यन्ते इति। नाम अस्मात् इत्युक्ते एतन्मार्गेण इति। सर्वे वर्णाः एतन्मार्गेण उत्पद्यन्ते। नाम साक्षात् कस्यापि नाम अवयवस्य आघातः नास्ति अत्र। एतत् स्थानम् अस्ति चेदेव खलु वर्णोत्पत्तिः भवति। एतत् सर्वमपि तालु भवति, परन्तु मध्ये मध्ये विद्यमानानां भागानां भिन्नानि भिन्नानि नामानि सन्ति। एतस्य एकं नाम, एतस्य एकं नाम, एतस्य एकं नाम इति अत्र मध्ये विद्यमानानां नामानि भिन्नानि भिन्नानि भवन्ति। अवगतं वा? दन्तमूलादारभ्य एतावत् पर्यन्तं नाम एतत् जिह्वामूल उपरि भागपर्यन्तं यः भागः विद्यते सः सर्वोऽपि भागः तालु। परन्तु अत्र अवयवाः कल्प्यन्ते। अयं कश्चन अवयवः, अयं कश्चन अवयवः, अयं कश्चन अवयवः इति अवयवाः कल्प्यन्ते। एवम् अन्ये प्रश्नाः उच्यते। मूर्धा इत्यस्य मूर्ध्नि इत्यपि नामान्तरम् अस्ति वा? श्लोके कुत्रचित् मूर्ध्नीया इति दृष्टं मया। मूर्धन् इति नकारान्तशब्दः, तस्य सप्तमी एकवचने मूर्ध्नि मूर्धनि इति रूपं द्वयं भवति। अतः सोदीर्णो मूर्ध्नि अभिहतः। ओ, सप्तम्याम् अस्ति। ओ, एवं, धन्यवादः। एवञ्च इदानीम् इ इति उच्चारणकाले भवन्तः अनुभवेन ज्ञातुं शक्नुवन्ति। इ इत्यत्र वस्तुतः इ इत्यत्र कुत्रापि वायोः ताडनं न भवति, साक्षात् वायोः निस्सरणमेव भवति। परन्तु यदा अन्यान् वर्णान् भवन्तः उच्चारयन्ति तदा ज्ञातुं शक्नुवन्ति। च छ ज झ यदा भवन्तः वदन्ति तदा भवतां नासिका जिह्वायाः उपाग्रभागः यत्र स्पृशति सः भागः तालुभागः इति वक्तव्यम्। अवगतं वा? एवं ऋटुरस नाम एतदपि वक्तव्यं। बहूनाम् अत्र अकु नाम एवं तत्र इदानीं इदानीं चवर्गस्य इ चु यशानाम् इति अत्र उक्तं। चु इत्यनेन चवर्गः सर्वोऽपि गृह्यते। चवर्गः नाम च छ ज झ ञ इति। अस्य वर्णस्य उच्चारणे बहूनां सन्देहः भवति कथम् उच्चारणीयः इति। वस्तुतः प्रान्तीयभाषासु एतत् पाठनरीतिः एव एतद् पाठनरीतिरेव भिन्ना भवति। परन्तु अस्य वर्णस्य ञ इति उच्चारणं कर्तव्यं। ञ इति नाम जिह्वायाः उपाग्रभागः अत्र तालुनि स्पृश्येत्।
तत्र अनुनासिकत्वमपि वर्तते इति कृत्वा ञो इति श्रूयते। अवगतं वा सर्वैः? किञ्चित् मध्ये ये भाषणं न कुर्वन्ति किञ्चित् ते म्यूट् कृत्वा भवन्ति इति अहं प्रार्थये। यतः सर्वेषाम् इतरेषां समस्या यथा न भवेत् तथा किञ्चित् प्रयत्नं कुर्वन्तु, अथवा पुनः अस्माभिरेव म्यूट् कर्तव्यम् इत्युक्ते तत्तु भवतां मोदाय न कल्पते। धन्यवादः। अस्तु, इदानीं कण्ठ्यौ अहौ इचुयशाः तालव्याः ओष्ठजौ उपु उपु नाम उकारः पु पवर्गः इत्येतौ उभौ ओष्ठजौ नाम ओष्ठयोः जन्यन्ते इमे वर्णाः उकारः एवं पवर्गीयवर्णाः नाम वर्णोच्चारणकाले नाम पवर्गे अत्र वायुवाघा नाम पवर्गोच्चारणकाले वायुः ओष्ठम् अथवा ओष्ठौ वा ताडयति। एवं ताडनेन क्षणकालं तावत् कश्चन ध्वनिः उत्पद्यते, सः ध्वनिः उकारः एवं पवर्गीयवर्णाः इति। मूर्धन्याः ऋटुरसाः स्मृताः। मूर्धन्याः नाम मूर्ध्नि जन्याः भवन्ति के इत्युक्ते ऋ टु ऋ ष इत्येते वर्णाः। इदानीम् अत्र बहूनां पुनः शङ्का, ऋ इत्यस्य उच्चारणं कथम् एवं र इत्यस्य उच्चारणं कथम् इति। नाम ऋ इत्यस्य नाम ऋ इति कश्चन स्वरः, ऋ नाम स्वरः, स्वरस्य लक्षणं किम् इत्युक्ते वायुवाघात अभावेन यत्र उच्चारणं भवति सः स्वरः। इदानीं ऋ इति उच्चारणकाले वायुवाघातः न भवेत्। इदानीम् एकं पदं भवन्तः स्वीकुर्वन्ति तर्हि सम्यक् अवगन्तुं शक्नुवन्ति। पितृधनं पितृधनं किमर्थं प्रकृतिः इत्येकं पदं वर्तते। इदानीं प्रकृतिः इत्यत्र पकारः नाम प्र इति पदं वर्तते, तदनन्तरं ककारः वर्तते, तदनन्तरम् अयं ऋकारः वर्तते। अयं ऋकारः कथम् उच्चारणीयः इत्युक्ते प्रकृतिः कृतिः कृतिः इति उच्चारणेन वायोः आघातः अस्माभिः न अनुभोक्तव्यः। यदा वयं प्रकृतिः इति वदामः, प्रकृतिः इति यदा उच्यते तदा वायोः आघातः अस्ति इति अनुभवेन भवन्तः ज्ञातुं शक्नुवन्ति। यदा अयं वायोः आघातः इति अस्ति इति भाति तत्र अस्य स्वरत्वं न सम्भवति। अतः सः रेफः नाम र इति व्यञ्जनं यदुच्यते तत्। इदानीं प्रकृतिः कृ इति सामान्यतया नाम वायोः ताडनादिना विना एव यत्र उच्चारणं भवति सः स्वरः। इदानीं तत्र स्वरलक्षणं युज्यते, यतः अनायासेन वायुः केनापि अवरोधेनैव नाम अवरोधेनैव वायुः मुखान् निस्सरति। तेन तत्र स्वयं प्रकाशनत्वं वर्तते। अतः ऋ इति पदस्य वायोः उच्चारणं यथा अनायासेन वायोः बहिः निस्सरणं भवति तथा उच्चारणं भवेत्। ऋ इति रेफस्य वायोः नाम ताडनं भवेत् स्थाने मूर्धनि। इदानीं वयं शत्रुः इति वदामः। शत्रुः इत्यत्र शकार तकार रेफो वर्तेते। इदानीं तकार रेफोच्चारणे शत्रुः शत्रुः इत्यत्र शत्रुः इत्यत्र भेदं पश्यन्तु। इदानीम् अस्माकं व्याकरणे शत्रु इति प्रत्ययः वर्तते। लटश्चतुषानचो अप्रथमासमानाधिकरणे इति एकं सूत्रमस्ति। तेन सूत्रेण शत्रु इति प्रत्ययः उच्यते। सः प्रत्ययः कः इत्युक्ते शत्रु प्रत्ययः। शत्रु नाम तकार ऋकारौ। यदा तकार ऋकारयोः उच्चारणं कुर्मः तदा शत्रु इत्येव वक्तव्यं। शत्रु इत्यनेन नाम तत्र वायोः ताडनादिकं वा आघातादिकं वा किमपि न भवेत्। परन्तु यदा अयम् अस्य शत्रुः वर्तते सः अस्य शत्रुः वर्तते इति वयं यदा वदामः तदा वायोः आघातः अस्ति इति अनुभवेन भवन्तः ज्ञातुं शक्नुवन्ति। शत्रुः इत्यत्र शत्रु इत्यत्र नाम बलात् वायोः मूर्ध्नि ताडनेन अयं वर्णः उत्पद्यते। अयं ऋकारस्य नाम एवं रेफस्य च उच्चारणे भेदः। इदानीं पवर्गीयवर्णानाम् उच्चारणं भवन्तः सर्वेपि जानन्ति इत्येव अहं चिन्तयामि। क्षम्यतां महोदय, in producing repa and rukara
In English, they say it as R is called trill. It is made. It's like continuously it taps the palate and we produce a sound ra. Is the same way the trill is not produced in Rukara, is it? In vowel Rukara, the tap is not produced, is it? तथा नास्ति इदानीं टापिंग नास्ति इत्युक्ते प्रकृतिः तत्रापि द्विवारं टापिंग वर्तते इदानीं रेफे बहुवारं टापिंग भवति तत्र द्विवारम् इत्येव नियमः नास्ति यदा अहम् अवगच्छामि इदानीं ऋकारे अचि नाम अच्भागः वर्तते रेफांशः वर्तते अयं रेफांशः द्वौ रेफौ वर्तेते इति शास्त्रे व्याकरणशास्त्रे प्रसिद्धतया उच्यते नाम ऋकारे कश्चन अजंसः वर्तते एवमेव द्वौ रेफौ वर्तेते इति व्यवहारः व्याकरणशास्त्रे द्वौ रेफौ इति यदा वदामः तदा तत्रापि नाम ट्रिल्स् नाम सः अपि ट्रिल् भवत्येव अवगतमिति अहं चिन्तयामि परन्तु रेफोच्चारणकाले अजंशः न भवति तत् टैपिंग बहुवारं भवति त्रिवारं वा चतुर्वारं वा किञ्चित् अधिकं भवति So in these two sounds we raise the tip of the tongue, touch the palate. The same point or back or front, the same point we touch the palate. Is it for both the sounds? Ra and ra. Not literally palate. Not literally palate. It is a little behind talu. Okay, what we say? You say something other for this cerebrum or something. Okay, it is not palate exactly. Okay. But the same point, not back or front. Okay. एवम् इदानीं भवन्तः उच्चारणपूर्वकं ज्ञातुं शक्नुवन्ति ट इति वदामः यदा वयम् अस्माकं जिह्वाग्रं तत्र मूर्ध्नि स्पृशति एवमेव जिह्वायाः किञ्चित् नाम वक्रता अपि भवति वक्रतापूर्वकं जिह्वाग्रस्पर्शः यत्र भवति सः भागः मूर्धा इति एवं लुतुलसाः दन्ताः लु इदानीं लु इत्यस्यापि उच्चारणे महान् नाम अभिप्रायभेदः नास्ति महान् विचारः कर्तव्यः अस्ति लु इत्येव वदन्तु तत्र रेफांशः न वक्तव्यः इदानीं लु इत्यत्र लु इति यः अच् वर्तते तत्र रेफांशः कोऽपि नास्ति केवलं लकारांशः कश्चन अच्भागः वर्तते तावदेव एवं तु तवर्गीयाः वर्णाः लकारः एवं सकारः एते सर्वेपि वर्णाः दन्त्याः दन्तेषु भागेषु जन्यन्ते नाम दन्तमूले वा दन्तपार्श्वयोः वा कुत्रापि दन्तसम्बन्धिनि भागे इमे लु तु ल स इति वर्णाः जन्यन्ते सर्वैः अवगतमिति चिन्तयामि यदि भवतां संशयादिकम् अस्ति तर्हि वाट्सप् द्वारा वा कथञ्चित् भवन्तः अभिप्रायप्रकटनं कर्तुं शक्नुवन्ति पुनः अग्रिमे सोमवासरे मिलामः यावत् शक्ति भवन्तः प्रतिदिनम् एकवारं वा इमान् श्लोकान् पठितुं प्रयत्नं कुर्वन्तु धन्यवादः महोदय धन्यवादः नमस्ते सर one उच्यतां अच्छा this can you explain this jnana ja plus na is how we are pronouncing it? We'll discuss later. It takes we will discuss later. It takes much time. Okay. No, I just wanted to tell you. I want to know because there was some other class they were telling North India they are doing, South India they are doing like this something. So I wanted to ask you. Okay. Thank you.